श्री नर्मदा देव्यै नमः। ध्यानार्थे अक्षतस्पञ्च समर्पयामि। एतावानर्ष महिमातो जायाश पूरुकः विश्वाभूतानि त्रिपादशामृतं दिवि पाद्योपाद्यं स्वर्गं मृगान्ते आचमनीयं जलं च समर्पयामि। ॐ दशमादिज्ञा सर्वभूतः समृतं मृगदाजं वसु साचक्रे वायव्यानारण्य ग्राम्या सजे भगवते श्री नर्मदायै नमः। ॐ हरिः ॐ युवा सुवासाः परिवेदयागशौ श्रेयान् भवति जायमानः दन्धीरासः कवयो नयन्ति स्वाद्यो मनसा देवयन्तः स्वां गन्धर्वा अगणन् स्वामिन्द्रस्वां बृहस्पतिः त्वामोघवरे सोमो राजा मृद्वान् क्षमादमुच्यत अक्षन्नमी मदन्तः जप्रिया अधुघद असोघद शवानवोग्रान् विजयामति जूजान् भिन्दते हरिभगवते मातेश्वरी नमः। गन्धाकुष्ठं समर्पयामि।